इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। सामान्यजन, श्रमप्रधान उद्योग, कृषक, कृषि, स्वास्थ्यादीनि च अर्थव्यवस्थायाः प्रमुखानि चालकानि लक्ष्यीकृत्य जीएसटी परिषदा कराधानस्य तर्कसंगतीकरणं स्वीकृत्य परिष्काराः विनिर्दिष्टाः। वित्तमन्त्री निर्मला सीतारामनः गतरात्रौ नवदेहल्यां वार्ताहरैः सह संलपन्ती उक्तवती यत् सामान्यजनेन सह मध्यमवर्गीय जनसमूहाधारितानां वस्तूनां वस्तुसेवाकरः 18%, 12%, 12%च 5% यावत् न्यूनीकृतमस्तीति। सा सूचितवती यत् एतानि सर्वाणि परिवर्तनानि अस्य मासस्य 22 दिनाङ्कात् नवरात्र्याः प्रथमदिवसाच्च प्रवर्तन्ते। श्रीमती सीतारामन इत्येषा अकथयत् यत् निर्णयस्यास्य उद्देश्यं जनसामान्याय सुलभतादानेन सह देशस्योपरि आश्वस्तिभावनायाः वर्धापनाय च अस्तीति। Insurance services from 18% currently will go into 2-3 different categories. Exemption of GST on all individual life insurance policy, whether term life, ULIP or endowment policies and reinsurance thereof. Exemption of GST on all individual health insurance policy, including family floater policies and policies for senior citizens and reinsurance thereof. वित्तमन्त्रिणा इतोपि घोषणा कृता यत् 33 जीवनरक्षक औषधयः 12%-त्मकाः भविष्यन्तीति। These reforms have been carried out with a focus on the common man. Every tax levied on common man's daily use items have gone through a rigorous looking into, and in most cases the rates have come down drastically. Labor-intensive industries have been given a good support. Farmers and agriculture as a whole will also benefit by the decisions we have taken today. Health-related also will benefit. वित्तमन्त्रिणा सूचितं यत् केशतैलं, प्रासाधनिकफेनकादीनि दैनन्दिनजीवनोपयोगीनि वस्तून्यपि केवलं 5%-त्मिक श्रेण्यां भविष्यन्तीति। सा इतोपि अकथयत् यत् कतिपय दुग्धाधारितवस्तूनि 5-0 श्रेण्याम् आगमिष्यन्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना वित्तमन्त्रिणा निर्मला सीतारामनेन घोषितेषु जीएसटी इत्यस्य नेक्स्ट जनरेशन रिफॉर्म्स इत्येतस्य प्रशंसा कृता। सामाजिकप्रसारमाध्यमे श्रीमोदी अवदत् यत् सर्वकारेण जीएसटी इत्यस्य मूल्यानां न्यूनीकरणस्य निर्णयः कृतः, येन सामान्यजनः, कृषकाः, लघुमध्यमोद्योगिनः, मध्यमवर्गः, महिलाः, युवकाश्च उपकृताः भविष्यन्तीति। सूचना प्रसारण राज्यमन्त्री डॉ एल मुरुगनः अवदत् यत् 79तमे स्वातन्त्र्यदिवसे प्रधानमन्त्रिणा नरेन्द्रमोदिना परिष्कारमुद्दिश्य यः स्वरः निर्धारितः आसीत्, तदनु दीपावलीतः पर्वणः प्राक् जनेभ्यः उत्सवोपहारलाभं दातुं जीएसटी परिष्कारात्मक निर्णयः निर्णीतः। सामाजिकप्रसारमाध्यमे डॉ मुरुगनः अवदत् यत् जीएसटी परिष्कारः न केवलं मूल्यानां तर्कसंगतीकरणमेव अस्ति, अपितु संरचनात्मक परिष्काराणां जीवनस्य सुगमतायाः विषयेष्वपि अस्ति इति, येन व्यवसायिनः एकीभूय अतीव सुगमतया कार्यं कर्तुं शक्नुवन्तीति। प्रधानमन्त्री नरेन्द्रमोदी अद्य नवदेहल्यां सिंगापुरदेशस्य समकक्षीयेण लॉरेंस बोंग इत्यनेन सह द्विपाक्षिकं मेलनं करिष्यति। विदेशमन्त्रालयः अवदत् यत् श्री बोंग वर्यस्य यात्रा भारत सिंगापुर राजनैतिक सम्बन्धस्य 6वर्षपूर्तौ समायोजितोऽस्तीति। केरलराज्ये अद्यारभ्य रविवासरपर्यन्तं सबरीमाला पर्वततीर्थे ओणमिति पूजा भविष्यति। ओणम् उत्सवस्य कृते ह्यः सायंकाले मन्दिरम् उद्घाटितमासीत्। रविवासरे सायंकाले पुनश्च निरुद्धं भविष्यति। भारतीय ऋतुविज्ञान विभागेन अद्य गुजरातराज्ये केषुचित् स्थानेषु अत्यधिकवृष्ट्या सह अतिवृष्टेरपि पूर्वानुमानं कृतमस्ति। एशिया कप हॉकी चैम्पियनशिप क्रीडायां भारत कोरिया देशयोः मध्ये द्वितीय सुपर 4 इति श्रेण्याः क्रीडा ह्यः बिहारस्य राजगीर स्पोर्ट्स कॉम्प्लेक्स क्रीडाङ्गणे 2-2 अङ्कैः समाङ्केन समाप्ता इति वार्ताः।